सर्वेभ्यो नमो नमः। सभी को सादर नमस्ते। नमो नमोदय सर। संस्कृत भारत्याः भाषण शिबिरे नमो नमः अध्यापिके। सर्वेषां हार्दिकं स्वागतम। संस्कृत भारती के निःशुल्क संभाषण शिविर के 10वें दिवस में आप सभी का हार्दिक स्वागत है। गीतम गायामः, गीत गाते हैं। पिच चंदनमस्मिन् देशे किसी का साउंड गुंजायमान हो रहा है, वेदांती जी मेरे पास नहीं, आप चले जाओ, मैं कक्षा ले रहा हूँ, बाद में बात करूँगा। मिलित्वा गीतम गायामः, मिलकर गीत गाते हैं। अग्रे अहम गायामि, आगे मैं गाता हूं। पृष्ठे भवन्तः गायन्तु, पीछे आप गाना। मृद पिच चंदनमस्मिन् देशे मृदपि च चन्दनमस्मिन् देशे मृदपि च चन्दनमस्मि देशे ग्रामो ग्रामः सिद्धवनम् ग्रामो सिद्धवनम् यत्र च बाला देवी स्वरूपा यत्र च बाला देवी स्वरूपा बालाः सर्वे श्रीरामः बालाः सर्वे श्रीराम मृदपि च चन्दनमस्मिन् देशे मृदपि च चन्दनमस्मि देशे ग्रामो ग्रामः सिद्धवनम् ग्रामो यत्र च बाला देवी स्वरूपा यत्र च बाला बालाः सर्वे श्रीरामः बालाः सर्वे श्रीराम बालाः सर्वे श्रीरामः बाला सर्वे श्रीराम हरिमन्दिरमिदमखिल शरीरम् हरिमन्दिरमिखिलमतिरसलीलम् हरिमन्दिरमिदमखिल शरीरम्
हरिमन्दिरमिदं शरीरं धन शक्ति जन सेवायै धनशक्तिजनसेवायै यत्र च क्रीडायै वनराजः यत्र च क्रीडायै वनराज धेनुर्माता परमशिवा परमशिवा माता परमशिवा धेनुर्माता परमशिवा नित्यं प्रातः शिवगुणगानम् नित्यं गुणगानं नित्यं प्रातः शिवगुणगानम् नित्यं प्रातः शिवगुणगानं दीपनुति खलु शत्रुपरा दीपनुति खलु शत्रुपरा मृदपि च चन्दन्मस्मिन् देशे ग्रामो ग्रामः सिद्धवनम् मृदपि च चन्दन अस्मिन् देशे ग्रामो ग्रामः ग्रामो सिद्धवनम् यत्र च बाला देवी स्वरूपा यत्र च बाला देवी स्वरूपा बालाः सर्वे श्रीरामः श्रीराम भाग्यविधायिनी चार्जित कर्म कर्म यत्र श्रम श्रियमर्जयति त्यागधनानां तपोनिधीनां गाथां गायति कविवाणी गातं गायति कविवाणी गाथां गायति कविवाणी गातं गायति कविवाणी गंगाजलमिव नित्यनिर्मलम् गङ्गाजलनिर्मलं गंगाजलमिव नित्यनिर्मलम् नित्यनिर्मलं ज्ञानं संसति यतिवाणी ज्ञानं संसति यतिवाणी ज्ञानं संसति यतिवाणी ज्ञानं संसति यतिवाणी हृदपि च चन्दन्मस्मिन् देशे वेदपि च चन्दनस्मिन् देशे ग्रामो ग्रामः सिद्धवनम् ग्रामो ग्रामः सिद्धवनं यत्र च बाला देवी स्वरूपा यत्र च च बाला देवी स्वरूपा बालाः सर्वे श्रीरामः बालाः सर्वे श्रीराम श्रीराम यत्र हि नैव स्वदेह विमोहः यत्र नैव यत्र हि नैव स्वदेह विमोहः मोह युद्धरतानां वीराणां युद्धरतानां वीराणां यत्र हि कृषकः कार्यरतः सन् यत्र हि कृषकः कार्यरतः यत्र हि कृषकः कार्यरतः सन् यत्र हि कृषकः कार्यकरीतं कार्यरतः सन् कार्यरतः सन् यत्र हि कृषकः कार्यरतः सन् यत्र हि कृषकः कार्यरतः सन् पश्यति जीवन साफल्यम् पश्यति जीवन साफल्यम् पश्यति जीवन साफल्यम् पश्यति जीवन साफल्यम् जीवन लक्ष्यम नहीं धन पदवी
जीवन लक्ष्यं नहीं धन पदवी धन पदवे जीवन लक्ष्यम नहीं धन पदवी जीवन लक्ष्यं नहीं धन पदवी यत्र च परशिव पद सेवा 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 हृदपि च चन्दन्मस्मिन् देशे चन्दन्नस्मिन् देशे ग्रामो ग्रामः सिद्धवनम् ग्रामो ग्रामसिद्धवनम् यत्र च बाला देवी स्वरूपा यत्र च बाला देवी स्वरूपा बालाः सर्वे श्रीरामाः बालाः सर्वे श्रीरामः बालाः सर्वे श्रीरामाः सर्वे श्रीरामः सर्वेभ्यो नमो नमः। सभी को नमो सादर नमः नमस्ते। नमः। सर्वे प्रसन्नाः कुशलाः कुशलाः अस्तु तर्हि पठामः कुशलः अग्रे चल। किं कुत्र कति कदा किं कुत्र कति कदा किं कुत्र कति कदा किं कुत्र कति कदा कुतः कथं किमर्थं कुतः कथं किमर्थं किं कुत्र कति कदा किं कुत्र कति कदा कुतः कथं किमर्थं कुतः कथं किमर्थं भवतः नाम किं भवत्याः नाम किं देशस्य नाम किं ग्रामस्य नाम किं विद्यालयस्य नाम किं बालकस्य नाम किं बालिकायाः नाम किं फलस्य नाम किं पुष्पस्य नाम किं स्थानस्य नाम किं मंदिरस्य नाम किं भवनस्य नाम किं सैनिकस्य नाम किं किं समझ में आया किं आंसर किम का प्रयोग कैसे करते हैं तद अवगतवन्तः किम कुत्र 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 राष्ट्रपति भवनं देहली नगरे अस्ति। राष्ट्रपति भवनं कुत्र अस्ति राष्ट्रपति भवनं देहली नगरे अस्ति। राष्ट्रपति भवनं देहली नगरे अस्ति। वैष्णो देवी मंदिरं जम्मू कश्मीरे अस्ति। वैष्णो देवी मंदिरं कुत्र अस्ति वैष्णोदेवी मन्दिरं कश्मीरे अस्ति। अस्तु। हिसार नगरं हरियाणा प्रदेशे अस्ति। हिसार नगरं कुत्र अस्ति नगरं हरियाणा प्रदेशे अस्ति। बालकाः विद्यालये सन्ति। बालकाः कुत्र सन्ति बालकाः विद्यालये सन्ति। माता गृहे अस्ति। माता कुत्र अस्ति माता गृहे अस्ति। मोदी जी प्रधानमंत्री निवास स्थाने अस्ति। मोदी जी कुत्र अस्ति मोदी जी प्रधानमंत्री निवास स्थाने अस्ति। देहली नगरं भारत देशे अस्ति। देहली नगरं कुत्र अस्ति देहली नगरं भारतदेशे अस्ति। कुत्र समझ में आगतम् आगतम् आम महोदय फलानि वृक्षे सन्ति। फलानि कुत्र सन्ति फलानि वृक्षे सन्ति। फलानि वृक्षे सन्ति। लेखनी कोशे अस्ति। लेखनी कुत्र अस्ति लेखनी कोशे अस्ति। तो कुत्र का प्रयोग कथं वयं कर्तुं शक्नुमः एतत् सर्वम् अवगतवन्तः समझ में आगतम् कुत्र किं कुत्र कति कति अंगुल्यः किं कुत्र कति कति अंगुल्यः सप्त किं कुत्र कटी कति हुई हैं क्या सप्त कति 3 अंगुलियां कटी हुई हैं सर आपकी स्क्रीन नहीं आ रही। स्क्रीन नहीं दिख रही सर। नहीं भवत्याः हस्ते कति अंगुल्यः 10 अंगुल्यः। सैनिकाः 20 सैनिकाः कति सैनिकाः 20 सैनिकाः। पंच शिक्षकाः कति शिक्षकाः पंच शिक्षकाः पंच
शिक्षिकाः शिक्षकाः 10 बालिकाः कति बालिकाः 10 बालिकाः 10 बालिकाः कति बालिकाः 10 बालिकाः 10 बालिकाः 10 छात्राः कति छात्राः 10 छात्राः 12 कदलीफलानि कति कदलीफलानि 12 कदलीफलानि 10 अंकन्यः कति अंकन्यः 10 अंकन्याः 8 लेखन्यः कति लेखन्यः लेखन्यः कति का प्रयोग कथं कुर्मः एतत् संख्या अवगतवन्तः एतत् कति कति का प्रयोग हम कैसे कर सकते हैं संख्या के लिए कर सकते हैं कति कितना कति कितने किम कुत्र कति कदा कदा उत्तिष्ठति सलोनी जी कदा उत्तिष्ठति अहं सप्तवादने उत्तिष्ठामि सप्तवादने उत्तिष्ठति बहु विलम्बेन उत्तिष्ठति भो शीघ्रम् उत्तिष्ठतु यः श्वेतहंसस्य दर्शनं कर्तुम् इच्छति सः शीघ्रम् उत्तिष्ठन्तु जो सफेद हंस के दर्शन करना चाहता है वो जल्दी उठे सम्यक श्वेत हंसस्य दर्शनं यः कर्तुम् इच्छति सः शीघ्रम् उत्तिष्ठतु अस्तु सलोनी जी नहीं पूजा जी कदा उत्तिष्ठति अहं 5:30 उत्तिष्ठामि उत्तमम् निशिगंधा जी कदा स्नानं करोति 8 स्नानं करोति करोमि सुशांत जी कदा अल्पाहारं करोति 12 वागे अहं 12 वादने अल्पाहार 12 वादने अल्पाहारं करोमि 4 बजे चतुर्वाद प्रातः काले कदा अल्पाहारं करोति प्रातः काले कदा अल्पाहारं करोति अस्तु मुन्ना शर्मा जी कदा पूजां करोति प्रातःकाले अहं साधनं पूजा करोमि कदा कदा सद्वादनं पूजा करोमि वादने सप्तवादने पूजां करोमि सप्तवादने पूजां करोमि स्पष्टं निमांगी जी कदा स्वाध्यायं करोति अहं 3:00 स्वाध्याय करोमि कदा करोति 3:00 जोर से वदतु उच्चैः वदतु 3:00 किं भवति त्रिवादने 3 o'clock त्रिवादने अहं त्रिवादने स्वाध्याय करोमि मैंने अहम समूहे एकम अभ्यास पुस्तकम प्रेषितवान समूह में मैंने एक अभ्यास पुस्तक भेजी है 100 पेज से ज्यादा की है शताधिक पृष्ठ संख्या अस्ति तत्र यदि एकवारम् उद्घाट्य एक बार उसको खोल करके यदि पठन्ति तत्र संपूर्ण समयं लिखितम अस्ति लिखा हुआ है अभी तो मैं बोल रहा हूँ उसमें लिखा हुआ है 1 वादनम 2 वादनम 3 वादनम 4 वादनम 5 वादनम 6 वादनम लिखितम अस्ति तत्र तर्हि समस्या एव न भविष्यति अवगतवन्तः जो मैंने 100 से ज्यादा पेज वाली भेजी है उसकी बात कर रहा हूँ ठीक है ना तो एक बार हम यदि तत् पठन्ति समस्या न भवति एतादृशी किं कुत्र कति कदा किं कुत्र कति कदा कुतः कुतः अहं देहलीतः मुंबई नगरं गच्छामि मुंबई नगरतः अहमदाबाद नगरं गच्छामि
अहमदाबाद नगरतः बेंगलुरु नगरम गच्छामि। बेंगलुरुतः कोच्चि नगरम गच्छामि। कोच्चितः तिरुवनंतपुरम गच्छामि। तिरुवनंतपुरमतः देहलीम् आगच्छामि। सुशांत जी, भवान् कुत्र गच्छति? हेलो सुशांत जी, भवान् कुत्र गच्छति? अहं मुम्बईतः गुजरात गच्छन्ति। गुजराततः राजस्थान गच्छन्ति। राजस्थानतः दिल्ली गच्छन्ति। दिल्लीं गच्छन्ति। हाँ, मुम्बईतः गुजरातं गच्छन्ति। गच्छामि जी। गुजराततः राजस्थानं गच्छामि जी। राजस्थानतः दिल्लीं गच्छामि। देहलीतः काश्मीरं गच्छामि जी। काश्मीरतः मुम्बै आगच्छामि। अस्तु, सम्पूर्ण भ्रमणं करोति। बजेट कियत् अस्ति एतत् भ्रमणस्य? बहु दीर्घ भ्रमणमस्ति। अस्तु, स्वप्ने भ्रमणमस्ति। स्वप्नं भ्रमणे जी, अस्तु। ज्योति जी, भवती अहं गृहतः मन्दिरं गच्छामि। मन्दिरतः गृहम् आगच्छामि। अहं गृहतः विद्यालयं गच्छामि। विद्यालयतः वाटिकां गच्छामि। वाटिकातः मन्दिरं गच्छामि। मन्दिरतः मित्रगृहं गच्छामि। मित्रगृहतः स्वगृहम् आगच्छामि। भवती कुत्र गच्छति? अहं गृहतः वाटिका गच्छामि। अहं वाटिकातः मन्दिरं गच्छामि। अहं मन्दिरतः मित्रस्य गृहं गच्छामि। मित्रस्य गृहतः वापस गृहे आगच्छति। मित्रगृहतः स्वगृहम् आगच्छामि। किं, कुत्र, कति, कदा, कुतः? अग्रे अस्ति कथम और किमर्थम। श्रीविद्या जी, कथम अस्ति? कथम अस्ति? सम्यक् अस्मि। अहं सम्यक् अस्मि। भवती कथम अस्ति? अहं सम्यक् अस्मि। अस्तु, सहना जी कथम अस्ति? अहं सम्यक् अस्मि। संस्कृत संभाषणं कथम अस्ति? सम्यक् अस्ति। संस्कृत संभाषणं कथम अस्ति? सम्यक् अस्ति। सम्यक् अस्ति। संस्कृत संभाषणं सम्यक् अस्ति। अस्तु, अग्रे अस्ति अधुना वातावरणं कथम अस्ति? वातावरणं सम्यक् अस्ति। वातावरणं सम्यक् अस्ति। किं? ग्रीष्मम् अस्ति। सम्यक् अस्ति। अग्रे अस्ति भवत्याः पितुः स्वास्थ्यं कथम् अस्ति? स्वाति कन्नुजी, भवती कथम् अस्ति? अहं सम्यक् अस्मि। उत्तमम्। उषा त्रिपाठी जी कथम् अस्ति? अहं सम्यक् अस्मि श्रीमान्। उत्तमम्। शुभम महतो जी
भवतः गृहे सर्वे जनाः कथं सन्ति? भवतः गृहे सर्वे जनाः कथं सन्ति? साध्वी चित्रा जी, भवती कथम अस्ति? सम्यक सम्यक सम्यक। अंजना जी कथम अस्ति? अहम कुशलम अस्ति। सम्यक। अस्मि अस्मि। कुशलम करोगे तो कुशलिनी बोलना पड़ेगा। सम्यक। कथम अंजना जी, भवत्या पति महोदय कथम अस्ति? मम पति महोदय कुशलम अस्मि। सम्यक अस्ति। सम्यक अस्ति। सम्यक अस्ति। पुत्री कथम अस्ति? पुत्री अपि सम्यक अस्मि। गृहं कथम अस्ति? सम्यक् अस्ति। गृहं कथम अस्ति? सम्यक। भवत्याः पति महोदयस्य विद्यालय कथम चलति? विद्यालय कैसा चल रहा है? विद्यालय कथम चलति? विद्यालय सम्यक चलति। अब कथम समझ में आगतम? कथम कैसे? कथम का प्रयोग कैसे करते हैं? समझ में आगतम। अग्रे अस्ति, अंतिमम अस्ति किमर्थम। किमर्थम महोदय जी, ये खत्म के लिए सम्यक ही आना है। नहीं, आप और भी बोल सकते हैं। मैंने तो आपसे पूछा आप कैसी हो, सहना आप कैसी हो, वातावरण कैसा है, पति महोदय कैसे हैं, माता कैसी है, पिता कैसे हैं, स्वास्थ्य कैसा है, घर कैसा है, स्कूल कैसा है, कैसा है। अब आप सम्यक न करोगे, आपको नहीं अहम तो रुग्णा अस्मि तरी है, रुग्णा अस्ति अहम स्वस्था अस्मि तो स्वस्थ है। सम्यक तो इसलिए ना कि जो मरे हुए को भी जिलाना है तो उसको ठीक बोलना पड़ेगा ना। वातावरण अरे शीतलम नहीं बोल सकते। हाँ सम्यक शीतलम अस्ति, वातावरणम शीतलम अस्ति, वातावरणम शीतलम अस्ति। मैं तो यहाँ अहम अत्र कथम इसका प्रयोग कर रहा हूँ। कथम, किम, कुत्र, कति, कदा, कुतः, कथम। कथम इत्यस्य प्रयोगम वयम कथम कुर्मः। कथम इसका प्रयोग हम कैसे करते हैं, ये अलग अलग वाक्य के द्वारा अलग अलग व्यक्ति से पूछ रहा हूँ। स्पष्टम अस्ति? तो आपका उत्तर है, आप जबरदस्ती बीमार पड़े हैं, खाट पे पड़े हैं, कह रहे हो मैं सम्यक हूँ, तो वो तो गड़बड़ है ना। तो वो तो फिर आपका जैसा उत्तर है वैसे दे सकते हैं। अत्र मुख्यम अस्ति कथम। कथम का प्रयोग कैसे करते हैं। एक एक सप्त ककार सन्ति, सप्त ककाराः सन्ति, 7 ककार होते हैं। क किम एक क, कुत्र दूसरा, किम कुत्र कति तृतीय है, किम कुत्र कति, किम कुत्र कति कदा चतुर्थ है, कुतः पंचम है, कथम षष्ठ है, किमर्थम सप्तम है। किमर्थम किमर्थम भोजनम, किमर्थम भोजनम जीवनार्थम, जलम किमर्थम जलम जीवनार्थम, जलम जीवनार्थम, औषधम किमर्थम औषधम आरोग्यार्थम, व्यायामः किमर्थम व्यायामः शरीर स्वास्थ्यार्थम, स्थालिका किमर्थम स्थालिका भोजनार्थम, किमर्थम संस्कृत संभाषणम किमर्थम। नेहा अनन्या सिंह जी, किमर्थम संस्कृत संभाषणम किमर्थम। नेहा जी, भवती अत्र किमर्थम आगच्छति। ज्ञानार्थम। नेहा जी, भवती अत्र किमर्थम आगच्छति। ज्ञानार्जनम। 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 भोजनम किमर्थम भोजनम बुभुक्षार्थम शरीरार्थम जीवनार्थम, जलम किमर्थम जलम जीवनार्थम, प्रकाशः किमर्थम प्रकाशः दर्शनार्थम, देखने के लिए, वरना देख नहीं पाएंगे ना। तो ऐसे ही संस्कृतम किमर्थम संस्कृतम भारतस्य एकतार्थम, एकतार्थम, संस्कृतम सामाजिक समरसतार्थम, सामाजिक समरसता के लिए,
भोजनम किमर्थम भोजनम क्षम्यतां संस्कृतं किमर्थम संस्कृतं सामाजिक समरसतार्थम सामाजिक समरसता के लिए संस्कृतं किमर्थम संस्कृतं उच्च नीच भेदभाव निवारणार्थम उच्च नीच भेदभाव निवारणार्थम संस्कृतं किमर्थम संस्कृतं भाषा भेद निवारणार्थम भाषा भेद निवारणार्थम संस्कृतं किमर्थम संस्कृतं क्षेत्रीयता निवारणार्थम क्षेत्रीयता का झगड़ा है ना, उच्च नीचता का झगड़ा है, सामाजिक समरसता का अभाव है, तो एतेषां सर्वेषां कृते किमर्थम भारतस्य एकतार्थम किमर्थम किस लिए अहम किमर्थम अत्र आगच्छामि अहम पाठनार्थम आगच्छामि भवन्तः किमर्थम आगच्छन्ति भवन्तः पठनार्थम आगच्छन्ति पठनार्थम अहम पाठनार्थम भवन्तः पठनार्थम किमर्थम समझ में आगतम नेहा जी समझ में आगतम न वा नेहा जी कुछ एक्शन नहीं आ रहा आपका पठनार्थम के बदले पठनाय नहीं आ सकता जी पठनाय आ सकता है लेकिन क्योंकि अर्थम पढ़ा रहे हैं इसलिए पठनार्थम बोल रहे हैं किमर्थम पढ़ा रहे हैं ना अर्थम जोड़ के पढ़ा रहे हैं एतद अर्थम पठनार्थम जैसा रोग वैसी दवाई तो रोग जब पठनार्थम वाला है तो दवा क्षम्यतां किमर्थम वाला है तो दवाई भी पठनार्थम वाली मिलेगी ना एतदर्थम कारणम पाठ्य बिंदु अस्ति किमर्थम पाठ्य बिंदु किमर्थम तो उस किमर्थम को बताने के लिए ऐसा ही उत्तर आना चाहिए इसलिए वो बताया अन्य कोपि प्रष्टुमिच्छति कुत्र कति कदा कुतः कथम किमर्थम तो अधुना अहम स्क्रीन शेयर करोमि तत्र एकं चित्रम अस्ति अभी मैं एक स्क्रीन शेयर करूंगा उसमें एक चित्र है तस्मिन् चित्रे सप्त ककाराणां प्रयोगं कुर्वन्तु उस चित्र में 7 ककारों का प्रयोग करना है और वाक्यानि वदन्तु और वाक्य बोलने हैं स्पष्टमस्ति स्पष्टम अब एक चित्र आपको दिखाऊंगा उस चित्र को देख करके भवन्तः सर्वे सप्त ककाराणां किम कुत्र कति कदा कुतः कथम किमर्थम एतेषां प्रयोगं कृत्वा वाक्यानि वदन्तु इनका प्रयोग करके आपको वाक्य बोलने हैं स्पष्टम अस्तु अग्रे चलामि भवतः नाम किं भवान् निवसति किं कुत्र कति कक्षा भवतां पार्श्वे ध्वनि आगच्छति वा न न न चलचित्रस्य ध्वनि आगच्छति न न ध्वनि न आगच्छति न महोदय अस्तु तर्हि तत् करोमि कृपया ध्वनि ना करें कृपया निवेदन है सभी से कृपया ध्वनि न कुर्वन्तु कृपया ध्वनि न करें जिनसे बोले बगैर रुका नहीं जा रहा है वो अपने माइक को म्यूट कर लें और उसके बाद खूब बोल लें जब पूरी मन की निकल जाए कि अब तो और नहीं बोल सकता तो फिर आप वो कर लें अनम्यूट कर लें कारणम अस्ति
पश्यन्तु वयं किं कुत्र कति कदा कुतः कथं किमर्थं किं कुत्र कति कदा कुतः कथं किमर्थम एतस्य विषये पठितवन्तः। इसके विषय में हम पढ़ चुके हैं। अधुना अत्र अस्मिन् चित्रे सप्तककाराः सप्तककाराणां प्रयोगं कुर्वन्तु। इस चित्र में 7 ककारों का प्रयोग करें। कह करोति कौन करेगा? अनिता गायकवाड़ जी नमस्ते। नमस्ते सर। महोदय करोति वा? चित्रे किं किम् अस्ति? व्यञ्जनम् उत्पीठिका। आप भवती किं कुत्र कति कदा कुतः कथं किमर्थम् एतेषां प्रयोगं करोति वा? चित्रं पश्यतु। चित्रं दृष्ट्वा सप्तककाराणां प्रयोगं कुर्वन्तु। कोनो बच्चा नहीं छै देखिए सबटा बड़ा लोग हम देखिए एक बच्चे कुमारी नहीं छोड़ जी किमस्ति अत्र केचन लघु लघु बालकाः आगच्छन्ति तेन अवगच्छन्ति वो समझते तो है नहीं। अतः ते किं कुर्वन्ति यथा इच्छन्ति तथा वार्तालापं कुर्वन्ति। जैसा चाहते हैं वैसी बातचीत करते रहते हैं। अतः सर्वेषां कृते म्यूट करने आवश्यकता भवति। सभी को म्यूट करने की आवश्यकता पड़ जाती है। तो कृपया एवं न कुर्वन्तु। कृपया ऐसा ना करें। यदा अहम अनम्यूट करोमि जब मैं अनम्यूट करता हूँ तदा भवन्तः किं कुर्वन्ति भवन्तः बहु कोलाहलं कुर्वन्ति। अतः पुनः म्यूट करने आवश्यकता भवति। फिर म्यूट करना पड़ता है। तो ऐसा ना करें कृपया। अधुना के अनम्यूट सन्ति? कौन कौन अनम्यूट है कृपया बोले। तो मैं अंजना शर्मा। अंजना जी चित्रं दृष्ट्वा कृपया सप्तककाराणां प्रयोगं करिष्यति। एतत् चित्रं पश्यतु। वृक्षं कुत्र अस्ति? सॉरी वृक्षः किम् अस्ति? वृक्षः किम् अस्ति? भोजनालय किम् चित्रे अस्ति? किम् अस्ति? वृक्षः किम् अस्ति? भोजनालय कुत्र अस्ति? भोजनालयः कुत्र अस्ति? वातानुयां कति सन्ति? भोजनं कुत अस्ति? स्थानं कथम् अस्ति? सानंद। स्थानं कथम् अस्ति? भोजनं किमर्थम् अस्ति? सानंद कति सन्ति? भोजनं किमर्थम् अस्ति? वातायनं कति अस्ति? हरि ओम। हरि ओम।
हरि ओम। हरि ओम। ध्वनि आगच्छति? आगच्छति। जी महोदय, अत्र एकवारं वदन्ति वा किं कुत्र कति कदा कुतः कथं किमर्थम्? किं कुत्र कति कदा कुतः कथं किमर्थम्? एतेषां प्रयोगं कृत्वा वाक्यानि वदन्ति वा? किमर्थम्? किम् अहं प्रयासं करोमि श्रीमन्? हाँ, वदतु वदतु। ओके। अत्र अत्र इदं कस्य चित्रम् अस्ति? पुनः वदतु। नहीं दोबारा। इदं किम् अस्ति? इदं किम् अस्ति? इदम् उत्पीठिका अस्ति। एषा उत्पीठिका अस्ति। एषा एषा का अस्ति? एषा उत्पीठिका अस्ति। महोदय जी, यहाँ उत्तर नहीं देने हैं। अच्छा, आपको जो 7 ककार है ना जी, कुत्र कति कदा कुतः कथम किमर्थम, इन 7 ककारों का प्रयोग करना है केवल। उत्तरस्य आवश्यकता नास्ति, 7 ककारों का प्रयोग करना है। किम इदम उत्पीठिका? उत्पीठिका कुत्र अस्ति? किम अस्ति? चित्रे किम किम अस्ति? चित्रे किम किम अस्ति? किम अस्ति? आसन्दस्य कति आसन्दाः सन्ति? कति आसन्दाः? नाम किम? कोई ओरिएंट के नाम से, कोई पीएसपीओ के नाम से भिन्न भिन्न नामतः व्यजनानि भवन्ति खलु। तो ऐसे व्यजनस्य नाम किम? दूरदर्शनस्य नाम किम? एलजी का हो सकता है, फिलिप्स का हो सकता है, किसी का भी हो सकता है ना। तर्हि दूरदर्शनस्य नाम किम? किम कुत्र कति कदा कुतः कुत्र? जनाः कदा प्रविशन्ति? जनाः अत्र कदा प्रविशन्ति? आसन्दः कुत्र अस्ति? वृक्षाः कुत्र सन्ति? किं कुत्र कति? कति आसन्दाः, कति व्यजनानि, कति दूरदर्शनानि, कति चित्राणि, कति गोलदीपाः, किं कुत्र कति कदा? व्यजनं कदा चलति? दूरदर्शनं कदा चलति? किं कुत्र कति कदा कुतः? व्यजनं कुतः अस्ति? महोदय अहं वदामि वा? वदतु। सुन्दरी वदामि वा महोदय? अरे महोदय वदतु, स्वागतं भवते, नमो नमः। नमो नमः महोदय। किं पीठिकायां किम् अस्ति? उत्तमम्। गृहं कुत्र अस्ति? उत्तमम्। कति पीठिकाया आसन्दाः अस्ति? आसन्दाः अस्ति सन्ति। यदि बहुवचन लगा दिया तो सन्ति। अस्ति। आसन्दः अस्ति, आसन्दाः सन्ति। कथं गृहं कथम् अस्ति? गृहं सुन्दरम् अस्ति। ई गृहं किमर्थम् अस्ति? गृहं निवासार्थम् अस्ति, विश्रामार्थम् अस्ति। उत्तमम्। जनाः कुतः अस्ति? जनाः कुतः अस्ति? सन्ति। प्रकाशः कुतः आगच्छति? प्रकाशः कुतः आगच्छति? प्रकाशः वातायनतः आगच्छति। ऊपर गोलदीप लगे हुए हैं ना, प्रकाशः गोलदीपेभ्यः आगच्छति। किं कुत्र कति कदा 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 जनाः कदा कथम् आगच्छति? कदा गृहम् आगच्छन्ति। प्रकाशः दूरदर्शनं कदा चलति? व्यजनं कदा चलति? उत्तमम् उत्तमम् उत्तमं, बहुत अच्छा। किम कुत्र कति कदा कुतः कथं किमर्थं। तो एवं अन्य कोऽपि वदति वा? द्वितीयं चित्रमस्ति, अत्र पश्यन्तु। द्वितीयचित्रमस्ति, यहाँ अत्रापि सप्तककाराणां प्रयोगं कुर्वन्तु। अहं प्रयासं करोमि। हाँ वदतु। नाम? रेखा जी वदतु। अस्मिन् चित्रे किं किं सन्ति? किं किम् अस्ति? इदं भोजनालयं
कुत्र अस्ति? हाँ, इदम नहीं होगा, भोजनालयः। अच्छा, एषः भोजनालय अथवा अयम भोजनालयः। अयं वो हमने पढ़ाया नहीं भोजनालयः, अयं भोजनालयः है। कुत्र? एषः भोजनालयः। एषः भोजनालयः कुत्र अस्ति? गन्तुमिच्छति? आम्। अस्मिन् भोजनालये जनाः कदा आगच्छन्ति? उत्तमम्। देखो, एवं कुर्वन्तु, अस्मिन् भोजनालये सम्यक् अस्ति वाक्यं, परन्तु यदि शॉर्ट लघुवाक्यं भवति चेत् सम्यक् भवति। भोजनालये जनाः कदा आगच्छन्ति, तो आप तो भवती तो पठितवती पूर्वम, अतः वदती, आपने पढ़ रखा इसलिए बोल दिया, परंतु ये नूतना है ना, इसलिए चक्कर पड़ जाएगा। अस्मिन मैडम ने कहाँ से बोल दिया? भोजनालये जनाः कदा आगच्छन्ति? उत्तमम्। कति? कति आसन्दाः सन्ति, कति वृक्षाः सन्ति, कति वातायनानि सन्ति? कति वातायनाः सन्ति? वातायनानि सन्ति। कति द्वाराणि सन्ति? भोजनालये जनाः, भोजनालयः जनाः कुतः, किम, क्षम्यतां, कथं न, भोजनालय कथम् अस्ति? भोजनालये जनाः किमर्थम् आगच्छन्ति? न आगच्छन्ति। किमर्थं न आगच्छन्ति? कोरोनार्थं न आगच्छन्ति। किमर्थम् आगच्छन्ति? भोजनालये भोजनार्थम् आगच्छन्ति। किमर्थम् आगच्छन्ति? भोजनार्थम् आगच्छन्ति। किं, कुत्र, कति, कदा, कुतः? जनाः कुतः आगच्छन्ति? जनाः गृहतः आगच्छन्ति, कार्यालयतः आगच्छन्ति। किं, कुत्र, कति, कदा, कुतः? कथं, किमर्थम्? उत्तमम्, उत्तमम्, बहुत अच्छा। अन्य कोऽपि वदति वा? अन्य कोऽपि वदति? एकवारं वदतु। महोदय, अहम् एक बार करोतु, चिन्ता नास्ति, करोतु। हेलो, उत्पीठिका किमस्ति? उच्चैः वदतु, किञ्चित् उच्चैः वदतु, थोड़ा जोर से बोले। हेलो, वदतु महोदय। जी बोले। कोई अन्य को भी वदतु, कोई दूसरा बोले। उनकी आवाज नहीं आ रही है तो। हाँ जी, वदतु कृपया। अस्मिन् चित्रे किम् अस्ति? एषः भोजनालयः कुत्र अस्ति? कति आसन्दाः सन्ति? कति आसन्दाः सन्ति? आसन्दाः सन्ति। जनाः कदा आगच्छन्ति? जनाः भवती एकवारं निमन्त्रणं ददातु, तदा एव आगमिष्यन्ति। जनाः कुतः आगच्छन्ति? अत्र जनाः किमर्थम् आगच्छन्ति? कथं जनाः न सन्ति? कथम् अत्र जनाः न सन्ति? कोरोनार्थम् अत्र जनाः न। उत्तमम्, उत्तमम्। किं, कुत्र, कति, कदा, कुतः, कथं, किमर्थं? थोड़ा मोटा मोटी समझ में आगतम् अथवा न आगतम्? आगतम्। मोटा मोटी समझ में आगतम्? किमस्ति? एतद् सप्तककार, 7 ककार संस्कृत भाषा में कोई भी प्रश्न पूछने का आधार है। एतेषां सप्तककाराणां विषये यदि भवन्तः जानन्ति, सप्तककाराणां विषये यदि जानन्ति, तो सर्वविध प्रश्नं भवन्तः कर्तुं शक्नुवन्ति। सब प्रकार के प्रश्न आप कर सकते हैं। जैसे किम,
सामने वाले से पत्रकार क्या पूछते हैं, वो इन्हीं 7 ककारों पे ही पूछते हैं। भवतः नाम किम, भवान कुत्र वसति, किम कुत्र कति, भवतः गृहे कति जनाः सन्ति, कति पुत्राः सन्ति, कति पुत्र्यः सन्ति, कति सदस्याः सन्ति, किम कुत्र कति, कदा भवान अत्र कदा आगच्छति, भवान कदा उत्तिष्ठति, कदा भोजनं करोति, कदा प्रचारं करोति, कदा पठनं करोति, कदा संभाषणं करोति, कदा खेलनं करोति, कदा शयनं करोति, कदा, किम कुत्र कति कदा, कुतः भवान कुतः मंदिरं गच्छति, भवान कुतः देवालयं गच्छति, भवान कुतः विद्यालयं गच्छति, भवान कुतः कार्यालयं गच्छति। अहम गृहतः कार्यालयं गच्छामि, कार्यालयतः मंदिरं गच्छामि, मंदिरतः भोजनालयं गच्छामि, भोजनालयतः वाटिकां गच्छामि, वाटिकातः गृहम् आगच्छामि। कुतः, कथं, भवतः स्वास्थ्य कथम् अस्ति, भवतः गृहे जनाः कथं सन्ति, भवान कथम् अस्ति, भार्या कथम् अस्ति, जनकः कथम् अस्ति, जननी कथम् अस्ति, पुत्रः कथम् अस्ति, पुत्री कथम् अस्ति, कथं, किमर्थं, भवान अत्र किमर्थम् आगच्छति, भवान तत्र किमर्थं न गच्छति, भवान मंदिरं किमर्थं गच्छति, पुस्तकालयं किमर्थं गच्छति, भोजनालयं किमर्थं गच्छति, क्रीडास्थानं किमर्थं गच्छति, व्यायामं किमर्थं करोति, संस्कृत संभाषणं किमर्थं पठति, संस्कृत संभाषणं किमर्थं, संस्कृत संभाषण किस लिए, संस्कृतं किमर्थं, संस्कृत किस लिए, किमर्थं, किम कुत्र कति कदा कुतः कथम किमर्थम। ये 7 ककार हैं। ये यदि समझ में आ गए तो सारे प्रकार के जो विकार हैं, अर्थात सारे प्रकार की जो समस्याएं हैं, उनको लगभग आप जान जाएंगे। कारण आपको प्रश्न पूछना आ गया, प्रश्न करना आ गया। तो ये 7 ककार बोलते हैं इनको संस्कृत में, सप्त ककाराः। अस्तु, तो इसलिए इस पे थोड़ा ज्यादा जोर दिया। आप सोचोगे गुरुजी कल भी पीछे पढ़ रहे थे और आज भी पूरा घंटा इसी पे निकाल दिया। तो ये 7 ककार जब तक नहीं आएंगे तावत पर्यंतम समस्यायाः समाधानम एव न भविष्यति। कारणम वयम संस्कृतम वदामः परंतु प्रश्न करणम न जानामः। प्रश्न करना ही नहीं जानते हैं तो फिर फायदा क्या हुआ। सर्वप्रथमम तु प्रश्नमेव भवति तदा एव पूर्तः ये सन्ति ते उत्तरम वदन्ति। सामने वाले से हम प्रश्न पूछेंगे तभी तो उत्तर देंगे ना वो। तो ये सप्त ककार है। तो अग्रे चलामि। अग्रे पश्यन्तु। उत्तरम किम, उत्तरम किम, अहम न जानामि, अहम न जानामि। उत्तरम किम, अहम न जानामि। किम लिखितम अस्ति। हाँ जी, अहम न जानामि। क्या लिखा हुआ जानते हैं क्या। अहम पठितुं न शक्नोमि। अहम न जानामि। अगर जानते हैं तो अहम जानामि, परंतु अहम तो न जानामि। किम लिखितम अस्ति। अहम न जानामि। अहम न जानामि। अत्र अस्ति, अत्र किम अस्ति। इसका उत्तर आपको ऐसे बोलना हो कि मैं नहीं जानता, मैं नहीं जानता। उसके लिए यहाँ बताया आपको अहम न जानामि, अहम न जानामि, अहम न जानामि, अहम न जानामि। किम लिखितम अस्ति। अहम न जानामि। किम लिखितम अस्ति। अहम न जानामि। पश्यन्तु। वदन्तु। एकम, एकम, द्वे, सर्वे वदन्तु। जो म्यूट है ते अपि वदन्तु। एकम, द्वे, किम अस्ति। मध्ये मध्ये जनाः बहिः गच्छन्ति आगच्छन्ति, बहिः गच्छन्ति आगच्छन्ति। बीच बीच में लोग बाहर चले जाते हैं और फिर वो क्या होता है, अभी मीटिंग से बाहर चले गए, मुझे मीटिंग में वापस जाना पड़ेगा। देखो आपको स्क्रीन पे दिखाई दे रहा होगा ना, वेटिंग रूम में 2 व्यक्ति हैं। अब एतेषां प्रवेशाय अहम,
पश्यन्ति। अब आपको दिखाई दे रहा है मुन्ना शर्मा जी और कार्तिक त्यागी, तो इनको एडमिट करना पड़ेगा। कारणं मध्ये मध्ये जना बहिः गच्छन्ति, अतः समस्या भवति। यदि अन्तः न आनयामि चेत् ते बहिः भवन्ति। वदन्तु एकम्, एकं, द्वे, द्वे, त्रीणि, चत्वारि, पञ्च, षट्, सप्त, अष्ट, नव, दश, एकादश, द्वादश, त्रयोदश, चतुर्दश, पंचदश, षोडश, सप्तदश, अष्टादश, नवदश, विंशतिः, एकविंशतिः, द्वाविंशतिः, त्रयोविंशतिः, चतुर्विंशतिः, पंचविंशतिः, षड्विंशतिः, सप्तविंशतिः, अष्टाविंशतिः, नवविंशतिः, त्रिंशत्, एकत्रिंशत्, द्वात्रिंशत्, त्रयस्त्रिंशत्, चतुस्त्रिंशत्, चतुस्त्रिंशत्, पंचत्रिंशत्, षड्त्रिंशत्, सप्तत्रिंशत्, अष्टत्रिंशत्, अष्टात्रिंशत्, नवत्रिंशत्, चत्वारिंशत्, एकचत्वारिंशत्, द्विचत्वारिंशत्, त्रिचत्वारिंशत्, चतुश्चत्वारिंशत्, पंचचत्वारिंशत्, षड्चत्वारिंशत्, सप्तचत्वारिंशत्, अष्टचत्वारिंशत्, नवचत्वारिंशत्, पंचाशत्, दश, विंशतिः, त्रिंशत्, चत्वारिंशत्, पञ्चाशत्, षष्टिः, सप्ततिः, अशीतिः, नवतिः, शतं, गतं। कः समयः? पंचवादनम। पंचाधिक पंचवादनम। कः समयः? पंचाधिक पंचवादनम। कः समयः? पंचाधिक षड्वादनम। पंचाधिक षड्वादनम। कः समयः? पंचाधिक नववादनम। कः समयः? पंचाधिक अष्टवादनम। कः समयः? पंचाधिक एकादशवादनम। कः समयः? पंचाधिक पंचवादनम। कः समयः? दशाधिक पंचवादनम। दशाधिक पंचवादनम। दशाधिक पंचवादनम। कः समयः? दशाधिक पंचवादनम। दशाधिक पंचवादनम। दशाधिक पंचवादनम। कः समयः? दशाधिक अष्टवादनम। कः समयः? दशाधिक नववादनम। दशाधिक नववादनम। कः समयः? दशोनपञ्चवादनम। दशोनपञ्चवादनम। कः समयः? दशोनषड्वादनम। कः समयः? दशोनसप्तवादनम। कः समयः? दशोनएकादशवादनम।
कः समयः दशो न दशो नववादनम् न नववादनम् कः समयः दशो न पञ्चवादनम् कः समयः दशो न पञ्चवादनम् पञ्चो न पञ्चवादनम् कः समयः पञ्चो न षड्वादनम् कः समयः पञ्चो न अष्टवादनम् कः समयः पञ्चो न सप्तवादनम् कः समयः पञ्चो न नववादनम् कः समयः पञ्चो न एकादशवादनम् कः समयः पञ्चो न दशवादनम् कः समयः पञ्चो न दशवादनम् कः समयः पञ्चो न पञ्चवादनम् सर्वे भवन्तु सुखिनः सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु सर्वे भद्राणि पश्यन्तु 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 मा कश्चित् दुःखभाग् भवेत् मा कश्चित् पूर्वमेकां कथां श्रावयामि। पहले एक कहानी सुनाता हूँ, ठीक है जी। एकां कथा अस्ति भय विषये। कस्य विषये अस्ति? भय विषये। यदा यदा वयं भयभीत होते हैं। आपकी आवाज नहीं आ रही। आ रही है बेटा सबको? पूजा जी आए? हाँ, बीच बीच में कटती है सर। अधुना आगच्छति? आम् आम्, अधुना आगच्छति। अस्तु तर्हि भय विषये अस्ति कथा। तो कथा अस्ति भगवान कृष्ण विषये, बलराम विषये, तेषां मित्रम् अस्ति सात्यकी विषये। अस्तु तर्हि एक बार ते तथा लघु बालका आसन्। तब वो बहुत छोटे बच्चे थे। यदा लघु बालक आसन् तदा ऐसा कथा। सर वॉइस ब्रेक हो रही है? हाँ, आम् आम्। अस्तु तर्हि रीड् करो। ध्वनि मन्दं मन्दम् आगच्छति। अस्तु तर्हि पूर्णमपि आगमिष्यति। उच्चारणं बहुत नेटवर्क इशू हो रहा है गुरुजी। अधुना सम्यक् अस्ति किम्? अधुना सम्यक् अस्ति। एकवारं श्रीकृष्णः बलरामः सात्यकी त्रयः मिलित्वा खेलन्ति। कति मिलित्वा खेलन्ति? त्रयः मिलित्वा खेलन्ति। गृह समीपं खेलन्ति। कुत्र खेलन्ति? गृह समीपं खेलन्ति। गृह समीपं किं कुर्वन्ति? खेलन्ति। पश्यन्तु ध्यानपूर्वकं। किं, कुत्र, कति, कदा, कुतः, कथं, किमर्थम् एतेषाम् अत्र प्रयोगं भविष्यति। उनका प्रयोग यहाँ पर होगा। अस्तु पश्यन्तु, अहम् एतेषां प्रयोगं कृत्वा एव प्रश्नानि पृच्छामि। प्रश्नाः पृच्छामि, प्रश्नान्। तो ते यदा खेलन्ति तदा समयस्य ध्यानं न, समयस्य चिन्तनं न कुर्वन्ति। ते यदा खेलन्ति तदा समयस्य चिन्तनं न कुर्वन्ति। कारणं लघु लघु बालकाः यदा खेलन्ति तदा पूर्ण मनोयोगेन खेलन्ति। जब खेलते तो पूरे मनोयोग से खेलते। अतः तेषां कृते किं समयस्य ज्ञानम् एव न भवति। समयस्य ज्ञानम् एव न भवति। अतः ते खेलन्ति, अग्रे गच्छन्ति। कुत्र गच्छन्ति?
अग्रे गच्छन्ति गृहतः अग्रे गच्छन्ति कुतः अग्रे गच्छन्ति गृहतः अग्रे गच्छन्ति गृहतः अग्रे गच्छन्ति पुनः खेलन्ति सम्यक् प्रकारेण खेलन्ति कथं खेलन्ति खेलन्ति अग्रे गच्छन्ति खेलन्ति अग्रे गच्छन्ति ग्राम समीपे वनम् अस्ति ग्राम समीपे किम् अस्ति ग्राम समीपे वनमस्ति ते वनं गच्छन्ति कुत्र गच्छन्ति वनं गच्छन्ति कुत्र गच्छन्ति वनं गच्छन्ति खेलन्ति अग्रे गच्छन्ति कुत्र गच्छन्ति खेलन्ति अग्रे गच्छन्ति बलरामः कृष्णः सात्यकी मिलित्वा संपूर्ण दिवसे खेलन्ति कदा खेलन्ति आनन्दस्य कृते आनन्दार्थं मनोविनोदार्थं आनन्दार्थं खेलन्ति किमर्थं खेलन्ति आनन्दार्थं खेलन्ति मनोविनोदार्थं खेलन्ति सायंकालः भवति किं भवति यदा सायंकालः भवति तदा अंधकारः भवति किं भवति अंधकारः भवति त्रयः चिन्तयन्ति अयि भो सायंकालः जातः अंधकारः जातः वयं कुत्र आगताः अस्माकं गृहं बहु दूरम् अस्ति अस्माकं गृहं कुत्र अस्ति बहु दूरम् अस्ति इदानीं किं करणीयं तदा त्रयः निश्चयं कुर्वन्ति उसमें बैटरी नहीं है 5% ही है त्रयः चिन्तयन्ति रात्रिविश्रामम् अत्रैव अत्रैव वनमस्ति किमस्ति वनमस्ति वने गजः अस्ति सिंहः अस्ति अश्वः अस्ति भल्लूकः अस्ति हिंस्राः पशवः सन्ति अतः प्राणरक्षा कृते जागरणम् आवश्यकम् तर्हि त्रयः जनाः सन्ति कति जनाः सन्ति जनद्वयं शयनम् एकः जागरणं एकः जागरणं पूर्वं कृष्णः शयनं करोति बलरामः शयनं करोति सात्यकी जागरणं करोति सात्यकी किं करोति एक होरा गच्छति द्विहोरा गच्छति सात्यकी जागरणं करोति अत्र गच्छति तत्र गच्छति एवं भ्रमणं करोति एवं कृष्णः अत्र शयनं करोति बलरामः अत्र शयनं करोति सात्यकी जागरणं करोति यदा रात्रि समये 11 वादनं भवति तदा शनै ध्वनि आगच्छति यदा एवं ध्वनि आगच्छति तदा सात्यकी किंचित चिन्तयति अरे किमपि अस्ति अत्र किमपि अस्ति सात्यकी शीघ्रं चलति सात्यकी कथं चलति पुनः ध्वनि आगच्छति पुनः किम् आगच्छति यदा एवं ध्वनि आगच्छति तदा सात्यकी किंचित भयभीतः भवति सः चिन्तयति अत्र कोऽपि अस्ति यदा सः अधिक भयभीतः भवति तदा किं भवति
तदा पुनः ध्वनि आगच्छति, पुनः ध्वनि आगच्छति, पुनः किम आगच्छति, ध्वनि आगच्छति, पुनः ध्वनि आगच्छति, उच्च ध्वनि आगच्छति, उच्चै ध्वनि आगच्छति, ऊ। यदा एवं ध्वनि आगच्छति तदा सात्विकी भयभीतः भवति, सः चिन्तयति कोऽपि दुष्टः, कोऽपि राक्षसः अत्र अस्ति, कोऽपि राक्षसः अत्र अस्ति, सः भयभीतः भवति। यदा अधिक भयभीतः भवति तदा इतोपि उच्चै ध्वनि आगच्छति, हो। अधुना सात्विकी चिन्तयति अत्र तु साक्षात् राक्षसः अस्ति। अत्र कः अस्ति, राक्षसः अस्ति, साक्षात् राक्षसः अस्ति। अतः सः पृष्ठे पश्यति, कुत्र पश्यति, पृष्ठे पश्यति। यदा पृष्ठे पश्यति तदा पृष्ठे एकः राक्षसः अस्ति। कः अस्ति, राक्षसः अस्ति। राक्षसः सात्विकीम् एवं स्वीकरोति, एवं, और सम्यक् प्रकारेण ताडयति। सम्यक् प्रकारेण किं करोति, ताडयति। यदा ताडयति तदा सात्विकी वदति भो बलराम एवं वदति। राक्षसः ताडनं करोति, सात्विकी मूर्छितः भवति। कः ताडनं करोति, राक्षसः ताडनं करोति, कः मूर्छितः भवति, सात्विकी मूर्छितः भवति। यदा सः वदति भो बलराम तदा बलरामः उत्तिष्ठति। कः उत्तिष्ठति, बलरामः उत्तिष्ठति। यदा बलरामः उत्तिष्ठति तदा बलरामः पश्यति कृष्णः अत्र शयनं करोति, सात्विकी तत्र शयनं करोति। बलरामः न जानाति सात्विकी मूर्छितः अस्ति, बलरामः न जानाति, चिन्तयति सात्विकी शयनं करोति, कृष्णः अपि शयनं करोति। बलरामः तत्र गच्छति, बलरामः तत्र गच्छति, बलरामः एवं भ्रमणं करोति। बलरामः किं करोति, बलरामः भ्रमणं करोति। एक होरा गच्छति, एक घंटा, एक होरा गच्छति, ध्वनि आगच्छति। किम आगच्छति, ध्वनि आगच्छति, मंदम मंदम ध्वनि आगच्छति। यदा एवं ध्वनि आगच्छति तदा बलरामः शीघ्रं शीघ्रं चलति। बलरामः कथं चलति, कोई हमें कहे जंगल में कि यहाँ राक्षस रहता है, भूत रहता है, और आवाज भी वैसी आने लगे तो हमारे कदम कैसे चलेंगे, बलरामः अपि तथैव चलति, बलरामः अपि तथैव चलति। यदा बलरामः शीघ्रं चलति तदा ध्वनि उच्चै आगच्छति, ध्वनि उच्चै आगच्छति। यदा ध्वनि उच्चै आगच्छति तदा बलरामः भयभीतः भवति। कः भयभीतः भवति, बलरामः भयभीतः भवति। हाँ जी बोलो सर। सर कब तक क्लास खत्म होगी, आप चले जाइए, आपको किसी ने पकड़ के थोड़ी रखा है। नहीं सर, इसलिए पूछ रहे थे क्योंकि हमारा बड़ा भाई काम करेगा और हम क्लास तो पूरी हो गई, अभी तो बेटा सिर्फ कहानी सुना रहा हूँ। ठीक है सर, आपकी इच्छा तो सुनिए। थैंक यू सर। नमस्ते जी। बलरामः भयभीतः भवति, पुनः ध्वनि आगच्छति। बलरामः पुनः भयभीतः भवति। राक्षसः पृष्ठे आगच्छति। राक्षसः कुत्र आगच्छति, पुनः ध्वनि करोति। एवं यदा ध्वनि करोति उषाजी तदा बलरामः चिन्तयति पृष्ठे राक्षसः अस्ति, स एवं पश्यति। यदा एवं पश्यति साक्षात् विशालकायः राक्षसः भवति। राक्षसः एवं स्वीकरोति, एवं तड़ा सम्यक् ताडनं करोति। किं करोति, सम्यक् ताडनं करोति।
राक्षस गले में आ गया, पता नहीं कहां से आ गया। सम्यक ताड़नम करोति बलरामः वदति भो कृष्णः भो कृष्णः भो कृष्णः रक्षतु भो कृष्णः। बलरामः मूर्छितः भवति। कः मूर्छितः भवति? बलरामः मूर्छितः भवति। राक्षसः सम्यक् ताडनां करोति, बलरामः मूर्छितः भवति, कृष्णः जागरणं करोति, उत्तिष्ठति। कृष्णः उत्तिष्ठति। कृष्णः तत्र शयनं करोति। न गच्छति। कृष्णः तत्र न गच्छति। कृष्णः तत्र न गच्छति। कृष्णः एक स्थाने उपविशति। कृष्णः किं करोति? कृष्णः एक स्थाने उपविशति। पश्यति अत्र बलरामः अस्ति, तत्र सात्यकी अस्ति। कृष्णः आनंदेन सर्वत्र पश्यति, परंतु अत्र तत्र भ्रमणं न करोति। अतः राक्षसः पुनः आगच्छति, पुनः आगच्छति, ध्वनिं करोति। किं करोति? ध्वनिं करोति। ओ, कृष्णः भयभीतः नास्ति, न भवति। भयभीतः न भवति। राक्षसः अनिता जी सः चिन्तयति अनिता तु भयभीता एव नास्ति, अतः राक्षसः पुनः ध्वनिं करोति। ओ, अधुना सहाना किंचित चिंतिता भवति, परंतु कृष्णः चिंतितः न भवति। यदा चिंतितः न भवति, यदा भयभीतः न भवति, तदा राक्षसः क्रोधितः भवति। कः क्रोधितः भवति? राक्षसः क्रोधितः भवति। यदा क्रोधितः भवति तदा पूर्ण सामर्थ्य द्वारा, पूर्ण ऊर्जा द्वारा ध्वनिं करोति, हू। परंतु कृष्णः भयभीतः न भवति। कृष्णः भयभीतः न भवति। राक्षसः बहु कुपितः भवति, अति कुपितः भवति, क्रोधितः भवति। पूर्ण सामर्थ्य द्वारा, पूर्ण ऊर्जा द्वारा, पूर्ण शक्ति द्वारा हू एवं यदा करोति, कृष्णः तदा अपि उषाजी भयभीतः न भवति। अधुना यह राक्षसः अस्ति, तस्य संपूर्ण ऊर्जा समाप्ता भवति। संपूर्ण ऊर्जा समाप्ता भवति। पूर्वं राक्षसः विशालकायः, अधुना राक्षसः कृशकायः, लघुकायः। पूर्वं उन्नतः, अधुना वामनः। भवन्तः श्रुतवन्तः, आप तो सुनी चुके कि रात में राक्षसों की ताकत बढ़ जाती है, पर जब उनका बाप उनको मिल जाता है तो वो उनकी ताकत घट भी जाती है। तो कृष्ण भयभीतः न भवति, राक्षसः अस्ति तस्य संपूर्ण ऊर्जा समाप्ति भवति। संपूर्ण ऊर्जायाः समाप्ति भवति। संपूर्ण ऊर्जायाः नाशं भवति। अधुना राक्षसः वामनः अस्ति, कृष्णः समीपं गच्छति, राक्षसम् एवं स्वीकरोति, तडातड सम्यक् ताडनं करोति। किं करोति? सम्यक् ताडनं करोति। अधुना राक्षसः अति कृशकायः भवति, अति कृशकायः। कृष्णः राक्षसं कोशे स्थापयति। कुत्र स्थापयति? कोशे। कुत्र स्थापयति? चिन्तयन्तु एषः राक्षसः, ऐसे सोचे कि यह राक्षस है। एतादृशः भवति, लघुकायः भवति, तो सः कोशे स्थापयति। कुत्र स्थापयति? कोशे स्थापयति। प्रातः कालः भवति, प्रातः कालः भवति, सूर्योदयः भवति। बलरामः उत्तिष्ठति, सात्यकी उत्तिष्ठति, त्रयः मिलित्वा स्वस्वगृहं गच्छन्ति। स्वस्वगृहं गच्छन्ति। यदा अग्रे गच्छन्ति, यदा ते किंचित अग्रे गच्छन्ति, तदा बलरामः एवं चलति, सात्यकी भी एवं चलति। मम शरीरे बहु पीड़ा अस्ति, मम
मम शरीरे बहु पीड़ा अस्ति। सात्विकी वदति मम शरीरे अपि बहु पीड़ा अस्ति, मम शरीरे अपि बहु पीड़ा अस्ति। कृष्णः हसति, कृष्णः हसति, मंदम मंदम हसति। कृष्णः पृच्छति भो बलराम है, भो बलराम किं जातम? बलराम वदति रात्रि समये एकः राक्षसः आगतः, सः राक्षसः मां बहु ताडितवान्, बहु ताडितवान्, बहु। तदा कृष्णः मंदम मंदम हसति। सः सात्विकीं पृच्छति भो सात्विकी किं जातम? सात्विकी वदति रात्रि समय एकः राक्षसः आगतः, सः मामपि, मुझे भी, मामपि बहु ताडितवान्, अहं तु मूर्छितः एव जातः, अहं तु मूर्छितः एव जातः। तदा कृष्णः वदति, हसति, पूर्वं कृष्णः हसति, पृच्छति किं भवान् तं राक्षसं जानाति? सात्विकी वदति आम्। बलरामं पृच्छति किं भवान् अपि तं राक्षसं जानाति? वदति आम्। कथं न जानामि, मां बहु ताडितवान् सः दुष्टः। तदा कृष्णः स्वकोशे एवं हस्तं करोति, एषः राक्षसः, हो एषः एव राक्षसः, एषः एव दुष्टः, मां बहु ताडितवान्, बहु ताडितवान्। परन्तु एषः तस्मिन् समये बहु विशालकायः आसीत्, अधुना तु कृशकायः अस्ति। तदा कृष्णः वदति मम मित्राणि, राक्षसः किमपि न भवति। अस्माकं मस्तिष्के यदा भयम् आगच्छति, यदा यदा वयं भयभीताः भवामः, तदा तदा स्वयमेव राक्षस आकार निर्माणं भवति, स्वयमेव भवति। पश्यन्तु, पश्यन्तु, अत्र पश्यन्तु, अत्र छाया अस्ति, छाया। रात्रि समये, पूर्णिमा रात्रि समये यदि वयं वनं गच्छामः, कृषि क्षेत्रं गच्छामः, तत्र वृक्षाः भवन्ति, लघु लघु पादपाः भवन्ति, तेषां छाया भवति। चांदनी रात में छाया होती है ना, उसको देख करके यदि डरे हुए मन वाले हैं तो वैसे ही भूत की आकृति बन जाएगी। तो बोले कि मित्राणि भयं किमपि न भवति, क्षम्यतां, राक्षसः किमपि न भवति। यदा भयभीताः भवामः, यदा यदा भयभीताः भवामः, तदा तदा राक्षसः दीर्घकायः, विशालकायः प्रतिभाति, प्रतीत होता हमें। राक्षसः किमपि न भवति। वयं यदा निर्भीकाः भवामः, भयरहिता भवामः, तदा राक्षसः किमपि कर्तुं न शक्नोति। जब हम निडर होते तो राक्षस कुछ नहीं कर सकता। अतः मित्राणि भवन्तः सर्वे चिन्तयन्ति। अब इस कथा से क्या सीखना है? भवन्तः चिन्तयन्ति संस्कृतं तु राक्षस सदृशम् अस्ति, संस्कृतम् अतीव कठिनम् अस्ति, संस्कृतं क्लिष्टम् अस्ति, संस्कृतम् अहं वक्तुं न शक्नोमि, मैं नहीं बोल सकता। एवं चिन्तयन्ति, ऐसा सोचते हैं। पहले से ही संस्कृत को राक्षस की तरह ऐसा विशाल मान लिया, ऐसा जटिल मान लिया, ऐसा कठिन मान लिया, तो क्या होगा? बोल ही नहीं पाएंगे। परंतु यदि कृष्ण सदृशम वयम एवं चिंतयामः, संस्कृतम सरलम, संस्कृतम मधुरम, संस्कृतम न केवलम सरलम, संस्कृतम अतीव सरलम, संस्कृतम मधुरम, संस्कृतम सरसम, सरसम, तर्हि किं भवति? संस्कृतम वयम सरलतया वक्तुम शक्नुमः, तो हम सरलता से बोल सकते हैं। और यदि हमने भूत बना लिया दिमाग में, संस्कृत तो इतनी कठिन है, मैं कभी बोल ही नहीं पाऊंगी, मैं कभी बोल ही नहीं पाऊंगा, तो जैसे बलराम और सात्यकी नहीं जीत पाए उस राक्षस से, और कृष्ण जी ने उसकी पिटाई कर करके ऐसा भूत बनाया उस राक्षस का, तो वही होगा। अतः संस्कृतम सरलम अस्ति, संस्कृतम मधुरम अस्ति। अधुना अपना चिंतन बदल दो, जो कठिन वाली बात है उसको सरल में ले आओ कि बहुत सरल है, संस्कृत तो बहुत सरल है। तो तेन किं भविष्यति? भवन्तः आनंदतया संस्कृतं वक्तुं शक्नुवन्ति। अस्तु, सम्यक्। तर्हि सुशांत जी, मिलामः श्वः, कल मिलते हैं। अनन्या जी, नेहा जी, उषा जी, पूजा जी, महोदय।
श्वः पुनर्मिलामः। नमो नमः। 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 कोई कुछ पूछना चाहता है? मैं कट कर रहा हूँ। कोऽपि किमपि प्रष्टुम इच्छति? सर मेरे को ग्रुप में शामिल कर लीजिए, वो बस बुक चाहिए मुझे। तो एकं वैयक्तिक संदेशं प्रेषयतु मम पार्श्वे। सर कुत्र? मम मोबाइल संख्या उपरि, दूरवाणी संख्या उपरि। वदतु श्रीमन्। वदामि वा? एक मिनिट।